कामान् पशुमान् भवति एवं वेद योगामाजतनं वेद आजतनवान् भवति संवत्सरो वा अवामाजतनम् आजतनवान् भवति यत्संवत्सरस्यायतनं वेद आजतनवान् देवदेवोत्तमा देवता सार्वभौमा अखिलाण्डकोटि ब्रह्माण्डनायका चतुर्वेदपदे चतुर्वेदमवतारया चतुर्वेदम् ॐ ह्रीं ओं ह्रीं ओं अग्निमीले पुरोहितं यज्ञस्य देवं देवो वत्सलिता प्राप्त चतुष्टेषतमाय कर्मणः आज्ञायत्वमग्निज देवभागमूर्जस्वती पयस्वती प्रजापतिरणमीवा लक्ष्मामावस्तेन दीशत मा वशवन्तो रुद्रस्य चेति परिवो वृणक्तु यजमानस्य वसून् पाहि ह्रीत्वं अग्नः जाजिवीगजे गृणानो हव्यदादये निहोदादस्य परेशि ह्रीत्वं सन्नो देवीरविष्टजापो भवन्तु वीरजे संयोरविश्रवन्तु नः हरिहित्वो स्वामिने महासदुर्वेदं प्रिये अभयोः कर्पूर्णा नानाविध परिमळ पत्रपुष्पाणि समर्पयामि